स्थापयामि सुदुर्गेनं मार्गयामि ओम कृष्णाय गोविन्दाय भूषणाय स्वाहा नमो नारायणाय सर्वोदरार्थे आसनं समर्पयामि नमो नारायणाय पादाम्बुजे पादासनं समर्पयामि नमो नारायणाय श्रीसर्गं स्वाहा नमो नारायणाय हृदयं नमः पुष्पाणि गौषध दीपस्वः दीपस्वः धूपदीपाचे प्रतिरक्षमन्यं तदार्गप्रथमतो धूपं गृहीत्वात् ॐ वनस्पतिरसो धूपं गन्धर्व्या सुमनोहर अर्घयं सर्वदेवानां योगयं प्रतिगृह्यता नारायणाय ब्रह्मणोपदीपाय नमो नमः पुत्रकाश महादीप सर्वत्र तुमिरपः सौभाग्यज्योति दीपय प्रतिकान्तप्रत्यात्तनियमस्वधा ततो नैवेद्यमात्रं गृह्याद्विख्यानं सैवताडनम् अपवन्धनं घनमुद्रा महामुद्रं परमीकरणानिदसमुद्रं दर्शये धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः ब्रह्मणे नमः महालक्ष्मी नमः हस्ते दक्षं गृहीत्वा क्लीं कृष्णाय गोविन्दाय रविचन्द्रवल्लभाय स्वाहा नमो जगद्पते गोविन्दाय नैवेद्यं निवेदयामि स्वाहा नैवेद्यं प्रत्याचमनीयं स्वधा नैवेद्यमुद्रस्य ॐ प्रणाय स्वाहा प्राणाय ज्ञानाय ज्ञानाय समानाय नैवेद्यं नमः नैवेद्यं प्रत्यजमन्यं सुधार गृहीत्वा ध्यानं भजे प्रदेकामण्डलं समस्तपापखण्डनं भजे प्रदेकामण्डलं समस्तपापखण्डनं सवाङ्गचित्तरञ्जनं सदैवानन्दानन्दना भजे प्रदेकवन्दनं समस्तपापखण्डनं कुम्भरवस्वाः श्रीधरश्रीगोविन्दाय ध्यानपुष्पाञ्जलि समर्पयामि नमस्करोमि नमो नमः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः गोविन्दाय नमो नमः हस्ते रक्तपुष्पार्घ्यं गृहीत्वा श्री सकलशक्त्याधार श्री सूर्यनारायण भगवानं प्रार्थये उमवाहयितं विभुजं दिनेश सप्तस्य बाहो त्रिमणिग्रहेश सिन्दूरवर्णं प्रतिमा प्रभास सिन्दूरवर्णं प्रतिमा प्रभासं भजामि सूर्यं कुलभूषित भजामि सूर्यं कुलभूषित भजामि सूर्यं कुलभूषित सत्यनारायणाय नवकरुणारण्यं समर्पयामि श्री सूर्यनारायणाय नमः आवाहयामि स्थापयामि अत्रावच्च श्री सूर्यनारायणाय नमो नमः ओम श्री गुरुभ्यो नमः इदगन्धपुष्पे नमः ओम परमगुरुभ्यो नमः नमः
श्रीगणेशाय नमः नमस्ते नमः नमस्ते गुरुभ्यो नमः नमस्ते नमः श्रीगणेशाय नमः